श्रीमन्नारायणीयम् दशकम् 46। अयि देवपुरा किल त्वयि स्वयमुक्तान्न शयेस्तनन्धये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी। पुनरप्यथ बालकैः समम् त्वयि लीला निरते जगत्पते फलसञ्चय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः। अयि ते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा। अयि दुर्विनयात्मकत्वया किममृत्सा बत वत्स भक्षिता इति मातृगिरम् चिरम् विभो विदधाम् त्वम् प्रतिजग्निषे हसन्। अयि ते सकलैर्विनिश्चिते विमतिश्चेद्वदनम् विदार्यताम् इति मातृविभर्सितो मुखम् विकसत्पद्मनिभम् व्यदारयः। अपि मृल्लवदर्शनोत्सुकाम् जननीम् ताम् बहु तर्पयन्निव पृथिवीम् निखिलान्न केवलम् भुवनान्यप्यखिलान्यदीदृशः। कुहचिद्वनमम्बुधिः क्वचिदभ्रम् कुहचिद्रसातलम् मनुजादनुजाः क्वचित्सुरा ददृशे किन्न तदा त्वदानने। कलशाम्बुधिशायिनम् पुनः परवैकुण्ठपदाधिवासिनम् स्वपुरश्च निजार्भकात्मकम् कथिता त्वान्न ददर्श सामुखे। विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थाम् जगताम् वदातनोत्। धृततत्त्वधियम् तदा क्षणम् जननीम् ताम् प्रणयेन मोहयन् स्तनमम्ब दिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम्।